ॐ श्री परमेश्वर स्तोत्रम्। जगदीश सुधीश भवेश विभो परमेश परात् परपूतपितः प्रणतं पतितं हतबुद्धिबलं जनतारणतारयतापितकं गुणहीनसुदीनमलिनमतिं त्वयि पातरिदातरिचापरतिं तमसारजसावृतवृत्तिमिमं जनतारणतारयतापितकम् मम जीवनमीनमिमं पतितं मरुगोरभुवि हसुविहमहो करुणाब्धिचलोर्मिजलानयनं जनतारणतारयतापितकं भववारणकारणकर्म ततो भवसिन्धुजले शिवमग्नमतः करुणाञ्च समर्प्य तरिं त्वरितं जनतारणतारयतापितकम् अतिनाश्य जनुर्मम पुण्यरुचे दुरितोघभरे परिपूर्णभुवः सुजगण्यमगण्यमपुण्यरुचिं जनतारणतारयतापितकं भवकारकनारकहारक हे भवतारकपातकदारक हे हरशङ्कर किङ्कर कर्मचयं जनतारणतारयतापितकं कृषितं चरमस्मि सुधां हितमे च्युतचिन्मय देहि वदान्यवर अतिमोहवशेन विनष्टकृतं जनतारणतारयतापितकं प्रणमामि नमामि नमामि भवं भवजन्मकृति प्रणिषूदनकं गुणहीनमनन्तमितं शरणं जनतारणतारयतापितकं जनतारणतारयतापितकं जगदीश सुधीश भवेश विभो परमेश परात् परपूतपितः प्रणतं पतितं हतबुद्धिबलं जनतारणतारयतापितकं गुणहीनसुदीनमलिनमतिं त्वयि पातरिदातरिचापरतिं तमसारजसावृतवृत्तिमिमं जनतारणतारयतापितकं मम जीवनमीनमिमं पतितं मरुगोरभुवि हसुविहमहो करुणाब्धिचलोर्मिजलानयनं जनतारणतारयतापितकं भववारणकारणकर्म ततो भवसिन्धुजले शिवमग्नमतः करुणाञ्च समर्प्य तरिं त्वरितं जनतारणतारयतापितकम् अतिनाश्य जनुर्मम पुण्यरुचे दुरितोघभरे परिपूर्णभुवः सुजगण्यमगण्यमपुण्यरुचिं जनतारणतारयतापितकं भवकारकनारकहारक हे भवतारकपातकदारक हे हरशङ्कर किङ्कर कर्मचयं जनतारणतारयतापितकं कृषितं चरमस्मि सुधां हितमे च्युतचिन्मय देहि वदान्यवर अतिमोहवशेन विनष्टकृतं जनतारणतारयतापितकं प्रणमामि नमामि नमामि भवं भवजन्मकृति प्रणिषूदनकं गुणहीनमनन्तमितं शरणं जनतारणतारयतापितकं जनतारणतारयतापितकं जगदीश सुधीश भवेश विभो परमेश परात् परपूतपितः प्रणतं पतितं हतबुद्धिबलं जनतारणतारयतापितकं गुणहीनसुदीनमलिनमतिं त्वयि पातरिदातरिचापरतिं तमसारजसावृतवृत्तिमिमं जनतारणतारयतापितकं मम जीवनमीनमिमं पतितं मरुगोरभुवि हसुविहमहो करुणाब्धिचलोर्मिजलानयनं जनतारणतारयतापितकं भववारणकारणकर्म ततो भवसिन्धुजले शिवमग्नमतः करुणाञ्च समर्प्य तरिं त्वरितं जनतारणतारयतापितकम् अतिनाश्य जनुर्मम पुण्यरुचे दुरितोघभरे परिपूर्णभुवः सुजगण्यमगण्यमपुण्यरुचिं जनतारणतारयतापितकं भवकारकनारकहारक हे भवतारकपातकदारक हे हरशङ्कर किङ्कर कर्मचयं जनतारणतारयतापितकं कृषितं चरमस्मि सुधां हितमे च्युतचिन्मय देहि वदान्यवर अतिमोहवशेन विनष्टकृतं जनतारणतारयतापितकं
प्रणमामि नमामि नमामि भवं भवजन्मकृतिप्रणिषूदनकं गुणहीनमनन्तमितं शरणं जनतारणतारयतापितकं जनतारणतारयतापितकं जगदीश सुधीश भवेश विभो परमेश परात् परपूतपितः प्रणतं पतितं हतबुद्धिबलं जनतारणतारयतापितकं गुणहीनसुदीनमलिनमतिं त्वयि चापरतिं तमसारजसावृतवृत्तिमिमं जनतारणतारयतापितकं मम जीवनमीनमिमं पतितं मरुगोरभुवि हसुविहमहो करुणाब्धिचलोर्मिजलानयनं जनतारणतारयतापितकं भववारणकारणकर्म ततो भवसिन्धुजले शिवमग्नमतः करुणाञ्च समर्प्य तरिं त्वरितं जनतारणतारयतापितकम् अतिनाश्य जनुर्मम पुण्यरुचे दुरितोघभरे परिपूर्णभुवः सुजगण्यमगण्यमपुण्यरुचिं जनतारणतारयतापितकं भवकारकनारकहारक हे भवतारकपातकदारक हे हरशङ्कर किङ्करकर्मचयं जनतारणतारयतापितकं कृषितं चरमस्मि सुधां हितमे च्युतचिन्मय देहि वदान्यवर अतिमोहवशेन विनष्टकृतं जनतारणतारयतापितकं प्रणमामि नमामि नमामि भवं भवजन्मकृतिप्रणिषूदनकं गुणहीनमनन्तमितं शरणं जनतारणतारयतापितकं जनतारणतारयतापितकं जगदीश सुधीश भवेश विभो परमेश परात् परपूतपितः प्रणतं पतितं हतबुद्धिबलं जनतारणतारयतापितकं गुणहीनसुदीनमलिनमतिं त्वयि चापरतिं तमसारजसावृतवृत्तिमिमं जनतारणतारयतापितकं मम जीवनमीनमिमं पतितं मरुगोरभुवि हसुविहमहो करुणाब्धिचलोर्मिजलानयनं जनतारणतारयतापितकं भववारणकारणकर्म ततो भवसिन्धुजले शिवमग्नमतः करुणाञ्च समर्प्य तरिं त्वरितं जनतारणतारयतापितकम् अतिनाश्य जनुर्मम पुण्यरुचे दुरितोघभरे परिपूर्णभुवः सुजगण्यमगण्यमपुण्यरुचिं जनतारणतारयतापितकं भवकारकनारकहारक हे भवतारकपातकदारक हे हरशङ्कर किङ्करकर्मचयं जनतारणतारयतापितकं कृषितं चरमस्मि सुधां हितमे च्युतचिन्मय देहि वदान्यवर अतिमोहवशेन विनष्टकृतं जनतारणतारयतापितकं प्रणमामि नमामि नमामि भवं भवजन्मकृतिप्रणिषूदनकं गुणहीनमनन्तमितं शरणं जनतारणतारयतापितकं जनतारणतारयतापितकं जगदीश सुधीश भवेश विभो परमेश परात् परपूतपितः प्रणतं पतितं हतबुद्धिबलं जनतारणतारयतापितकं गुणहीनसुदीनमलिनमतिं त्वयि चापरतिं तमसारजसावृतवृत्तिमिमं जनतारणतारयतापितकं मम जीवनमीनमिमं पतितं मरुगोरभुवि हसुविहमहो करुणाब्धिचलोर्मिजलानयनं जनतारणतारयतापितकं भववारणकारणकर्म ततो भवसिन्धुजले शिवमग्नमतः करुणाञ्च समर्प्य तरिं त्वरितं जनतारणतारयतापितकम् अतिनाश्य जनुर्मम पुण्यरुचे दुरितोघभरे परिपूर्णभुवः सुजगण्यमगण्यमपुण्यरुचिं जनतारणतारयतापितकं भवकारकनारकहारक हे भवतारकपातकदारक हे हरशङ्कर किङ्करकर्मचयं जनतारणतारयतापितकं
कृषितं चरमस्मि सुधां हितमे च्युतचिन्मय देहि वदान्यवर अतिमोहवशेन विनष्टकृतं जनतारणतारयतापितकं प्रणमामि नमामि नमामि भवं भवजन्मकृति प्रणिषूदनकं गुणहीनमनन्तमितं शरणं जनतारणतारयतापितकं जनतारणतारयतापितकं जगदीश सुधीश भवेश विभो परमेश परात् परपूतपितः प्रणतं पतितं हतबुद्धिबलं जनतारणतारयतापितकं गुणहीनसुदीनमलिनमतिं त्वयि पातरिदातरि चापरतिं तमसारजसावृतवृत्तिमिमं जनतारणतारयतापितकं मम जीवनमीनमिमं पतितं मरुगोरभुविह सुविहमहो करुणाब्धिचलोर्मिजलानयनं जनतारणतारयतापितकं भववारणकारणकर्म ततो भवसिन्धुजले शिवमग्नमतः करुणाञ्च समर्प्यतरिं त्वरितं जनतारणतारयतापितकम् अतिनाश्य जनुर्मम पुण्यरुचे दुरितोघभरे परिपूर्णभुवः सुजगण्यमगण्यमपुण्यरुचिं जनतारणतारयतापितकं भवकारकनारकहारक हे भवतारकपातकदारक हे हरशङ्कर किङ्कर कर्मचयं जनतारणतारयतापितकं कृषितं चरमस्मि सुधां हितमे च्युतचिन्मय देहि वदान्यवर अतिमोहवशेन विनष्टकृतं जनतारणतारयतापितकं प्रणमामि नमामि नमामि भवं भवजन्मकृति प्रणिषूदनकं गुणहीनमनन्तमितं शरणं जनतारणतारयतापितकं जनतारणतारयतापितकं जगदीश सुधीश भवेश विभो परमेश परात् परपूतपितः प्रणतं पतितं हतबुद्धिबलं जनतारणतारयतापितकं गुणहीनसुदीनमलिनमतिं त्वयि पातरिदातरि चापरतिं तमसारजसावृतवृत्तिमिमं जनतारणतारयतापितकं मम जीवनमीनमिमं पतितं मरुगोरभुविह सुविहमहो करुणाब्धिचलोर्मिजलानयनं जनतारणतारयतापितकं भववारणकारणकर्म ततो भवसिन्धुजले शिवमग्नमतः करुणाञ्च समर्प्यतरिं त्वरितं जनतारणतारयतापितकम् अतिनाश्य जनुर्मम पुण्यरुचे दुरितोघभरे परिपूर्णभुवः सुजगण्यमगण्यमपुण्यरुचिं जनतारणतारयतापितकं भवकारकनारकहारक हे भवतारकपातकदारक हे हरशङ्कर किङ्कर कर्मचयं जनतारणतारयतापितकं कृषितं चरमस्मि सुधां हितमे च्युतचिन्मय देहि वदान्यवर अतिमोहवशेन विनष्टकृतं जनतारणतारयतापितकं प्रणमामि नमामि नमामि भवं भवजन्मकृति प्रणिषूदनकं गुणहीनमनन्तमितं शरणं जनतारणतारयतापितकं जनतारणतारयतापितकं जगदीश सुधीश भवेश विभो परमेश परात् परपूतपितः प्रणतं पतितं हतबुद्धिबलं जनतारणतारयतापितकं गुणहीनसुदीनमलिनमतिं त्वयि पातरिदातरि चापरतिं तमसारजसावृतवृत्तिमिमं जनतारणतारयतापितकं मम जीवनमीनमिमं पतितं मरुगोरभुविह सुविहमहो करुणाब्धिचलोर्मिजलानयनं जनतारणतारयतापितकं भववारणकारणकर्म ततो भवसिन्धुजले शिवमग्नमतः करुणाञ्च समर्प्यतरिं त्वरितं जनतारणतारयतापितकम् अतिनाश्य जनुर्मम पुण्यरुचे दुरितोघभरे परिपूर्णभुवः सुजगण्यमगण्यमपुण्यरुचिं जनतारणतारयतापितकं
भवकारक नारक हारक हे भवतारक पातक दारक हे हरशङ्कर किङ्कर कर्मचयं जनतारणतारयतापितकं कृषितं चरमस्मि सुधां हितमे च्युतचिन्मय देहि वदान्यवर अतिमोहवशेन विनष्टकृतं जनतारणतारयतापितकं प्रणमामि नमामि नमामि भवं भवजन्मकृति प्रणिषूदनकं गुणहीनमनन्तमितं शरणं जनतारणतारयतापितकं जनतारणतारयतापितकं जगदीश सुधीश भवेश विभो परमेश परात् परपूतपितः प्रणतं पतितं हतबुद्धिबलं जनतारणतारयतापितकं गुणहीनसुदीनमलिनमतिं त्वयि चापरतिं तमसारजसावृतवृत्तिमिमं जनतारणतारयतापितकं मम जीवनमीनमिमं पतितं मरुगोरभुविह सुविहमहो करुणाब्धिचलोर्मिजलानयनं जनतारणतारयतापितकं भववारणकारणकर्म ततो भवसिन्धुजले शिवमग्नमतः करुणाञ्च समर्प्य तरिं त्वरितं जनतारणतारयतापितकम् अतिनाश्य जनुर्मम पुण्यरुचे दुरितोघभरे परिपूर्णभुवः सुजगण्यमगण्यमपुण्यरुचिं जनतारणतारयतापितकं भवकारक नारक हारक हे भवतारक पातक दारक हे हरशङ्कर किङ्कर कर्मचयं जनतारणतारयतापितकं कृषितं चरमस्मि सुधां हितमे च्युतचिन्मय देहि वदान्यवर अतिमोहवशेन विनष्टकृतं जनतारणतारयतापितकं प्रणमामि नमामि नमामि भवं भवजन्मकृति प्रणिषूदनकं गुणहीनमनन्तमितं शरणं जनतारणतारयतापितकं जनतारणतारयतापितकं जगदीश सुधीश भवेश विभो परमेश परात् परपूतपितः प्रणतं पतितं हतबुद्धिबलं जनतारणतारयतापितकं गुणहीनसुदीनमलिनमतिं त्वयि चापरतिं तमसारजसावृतवृत्तिमिमं जनतारणतारयतापितकं मम जीवनमीनमिमं पतितं मरुगोरभुविह सुविहमहो करुणाब्धिचलोर्मिजलानयनं जनतारणतारयतापितकं भववारणकारणकर्म ततो भवसिन्धुजले शिवमग्नमतः करुणाञ्च समर्प्य तरिं त्वरितं जनतारणतारयतापितकम् अतिनाश्य जनुर्मम पुण्यरुचे दुरितोघभरे परिपूर्णभुवः सुजगण्यमगण्यमपुण्यरुचिं जनतारणतारयतापितकं भवकारक नारक हारक हे भवतारक पातक दारक हे हरशङ्कर किङ्कर कर्मचयं जनतारणतारयतापितकं कृषितं चरमस्मि सुधां हितमे च्युतचिन्मय देहि वदान्यवर अतिमोहवशेन विनष्टकृतं जनतारणतारयतापितकं प्रणमामि नमामि नमामि भवं भवजन्मकृति प्रणिषूदनकं गुणहीनमनन्तमितं शरणं जनतारणतारयतापितकं जनतारणतारयतापितकं जगदीश सुधीश भवेश विभो परमेश परात् परपूतपितः प्रणतं पतितं हतबुद्धिबलं जनतारणतारयतापितकं गुणहीनसुदीनमलिनमतिं त्वयि चापरतिं तमसारजसावृतवृत्तिमिमं जनतारणतारयतापितकं मम जीवनमीनमिमं पतितं मरुगोरभुविह सुविहमहो करुणाब्धिचलोर्मिजलानयनं जनतारणतारयतापितकं भववारणकारणकर्म ततो भवसिन्धुजले शिवमग्नमतः करुणाञ्च समर्प्य तरिं त्वरितं जनतारणतारयतापितकं
अतिनाश्य जनुर्मम पुण्यरुचे दुरितोघभरे परिपूर्णभुवः सुजगण्यमगण्यमपुण्यरुचिं जनतारणतारयतापितकं भवकारकनारकहारक हे भवतारकपातकदारक हे हरशङ्कर किङ्कर कर्मचयं जनतारणतारयतापितकं कृषितञ्चरमस्मि सुधां हितमे युतचिन्मय देहि वदान्यवर अतिमोहवशेन विनष्टकृतं जनतारणतारयतापितकं प्रणमामि नमामि नमामि भवं भवजन्मकृति प्रणिषूदनकं गुणहीनमनन्तमितं शरणं जनतारणतारयतापितकं जनतारणतारयतापितकम् जगदीश सुधीश भवेश विभो परमेश परात् परपूतपितः प्रणतं पतितं हतबुद्धिबलं जनतारणतारयतापितकं गुणहीनसुदीनमलिनमतिं त्वयि पातरिदातरि चापरतिं तमसारजसावृतवृत्तिमिमं जनतारणतारयतापितकं मम जीवनमीनमिमं पतितं मरुगोरभुविह सुविहमहो करुणाब्धिचलोर्मिजलानयनं जनतारणतारयतापितकं भववारणकारणकर्म ततो भवसिन्धुजले शिवमग्नमतः करुणाञ्च समर्प्यतरिं त्वरितं जनतारणतारयतापितकम् अतिनाश्य जनुर्मम पुण्यरुचे दुरितोघभरे परिपूर्णभुवः सुजगण्यमगण्यमपुण्यरुचिं जनतारणतारयतापितकं भवकारकनारकहारक हे भवतारकपातकदारक हे हरशङ्कर किङ्कर कर्मचयं जनतारणतारयतापितकं कृषितञ्चरमस्मि सुधां हितमे च्युतचिन्मय देहि वदान्यवर अतिमोहवशेन विनष्टकृतं जनतारणतारयतापितकं प्रणमामि नमामि नमामि भवं भवजन्मकृति प्रणिषूदनकं गुणहीनमनन्तमितं शरणं जनतारणतारयतापितकं जनतारणतारयतापितकम् जगदीश सुधीश भवेश विभो परमेश परात् परपूतपितः प्रणतं पतितं हतबुद्धिबलं जनतारणतारयतापितकं गुणहीनसुदीनमलिनमतिं त्वयि पातरिदातरि चापरतिं तमसारजसावृतवृत्तिमिमं जनतारणतारयतापितकं मम जीवनमीनमिमं पतितं मरुगोरभुविह सुविहमहो करुणाब्धिचलोर्मिजलानयनं जनतारणतारयतापितकं भववारणकारणकर्म ततो भवसिन्धुजले शिवमग्नमतः करुणाञ्च समर्प्यतरिं त्वरितं जनतारणतारयतापितकम् अतिनाश्य जनुर्मम पुण्यरुचे दुरितोघभरे परिपूर्णभुवः सुजगण्यमगण्यमपुण्यरुचिं जनतारणतारयतापितकं भवकारकनारकहारक हे भवतारकपातकदारक हे हरशङ्कर किङ्कर कर्मचयं जनतारणतारयतापितकं कृषितञ्चरमस्मि सुधां हितमे च्युतचिन्मय देहि वदान्यवर अतिमोहवशेन विनष्टकृतं जनतारणतारयतापितकं प्रणमामि नमामि नमामि भवं भवजन्मकृति प्रणिषूदनकं गुणहीनमनन्तमितं शरणं जनतारणतारयतापितकं जनतारणतारयतापितकम् इति श्रीपरमेश्वरस्तोत्रं सम्पूर्णम्।